नमो नमः। सारस्वतवाहिन्यां सुस्वागतम्। भारतीयसङ्गीतशास्त्रपरम्परायां मुख्यमङ्गं वहति शार्ङ्गदेवस्य सङ्गीतरत्नाकरः। सङ्गीतरसिकाः भवन्तः अलङ्कारविषये श्रुतवन्तः एव। सङ्गीतरत्नाकरे अपि शार्ङ्गदेवः तद्विषये विस्तरेण उदाहृत्य च व्यवृणोत्। सङ्गीतरत्नाकरे प्रयुक्तस्य अलङ्कारशब्दस्य अर्थः आधुनिकप्रयोगात् भिन्नः। तर्हि कोऽयमलङ्कारः? विशिष्टवर्णसन्दर्भः अलङ्कारः इति स्वराध्यायाख्ये प्रथमाध्याये षष्ठे प्रकरणे उच्यते। अतः स्वराणां विशिष्टविनियोगः एव अलङ्कारः। इदानीं कानिचन उदाहरणानि वीक्षामहे। आदौ विस्तीर्णनाम अलङ्कारस्य लक्षणम्। स्थित्वा स्थित्वा स्वरैर्दीर्घैः सविस्तीर्णोऽभिधीयते। सा री ग म प ध अग्रे निष्कर्षः। ह्रस्वैः स्वरैः स निष्कर्षो द्विर्द्विरुक्तैर्निरन्तरैः। ससरिरि गगमम पपधधनिनि आ। इदानीं हसितम्। यत्रैकोत्तरवृद्धाभिरावृत्तिभिरुदीरिताः आरुह्यन्ते स्वराः प्राह हसितं तं शिवप्रियः। सरि रि ग ग ग म म म म प प प प प ध ध ध ध ध ध नि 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 आ आ आ अभ्युच्चयं नाम अग्रिमः अलङ्कारः। एकान्तरस्वरारोहमाहुरभ्युच्चयं बुधाः। स गा प नि आ। वेणीनामक अलङ्कारः यथा त्रयाणां तु त्रिरावृत्तौ पृथग् वेणिरुदीरितः। स स स रि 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 ग ग ग म म म प प प ध ध ध आ। अग्रे आक्षेपालङ्कारः। त्रिस्वराश्चेत्कलाः पूर्वपूर्वत्यागोर्ध्वसङ्क्रमैः। सरि गरि गम गम पम पध पध नि आ। अन्येऽपि अलङ्काराः स्वराध्याये निरूप्यन्ते। एवम् आहत्य 63 अलङ्काराः प्रस्तुताः। इदानीमपि अभ्यासे प्रयोगे च ईदृशविन्यासाः लक्ष्यन्ते। अतः शास्त्रीयाः रुचिरसंज्ञाः उचितस्थानेषु प्रयोक्तुं शक्याः ननु? धन्यवादाः।